ओम श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम यस स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभ विष्णवे नमः। समस्त भूतानामादिभूताय भूभ्रते अनेक रूप रूपाय विष्णवे प्रभ विष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वसा युधिष्ठिराशान्तनवं पुनरेवाभ्यं भासत। युधिष्ठिरा उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मचन्तः प्राप्नुयुर्मानवा शुभम्। ओ धर्मः सर्वधर्माणां भवत् परमो मतः किं जपन् मोच्यते जन्तुजन् संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं धर्मसधर्मज्ञं लोकानां कीर्तिवर्धनं ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एकमे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा। परमं यो महातेजः परमं यो महातपः परमं यो महद्ब्रह्म परमं यः पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां यो व्यः पिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभः परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृत भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च भूतानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरीव च। योगो योगिविन्दां नेतां प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिनानिधिर्व्ययः सम्भवो भावनो भर्ता प्रभो प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्तुवन् अनादिनिधिनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तुष्टा अस्तविष्टास्तविरो ध्रुवः। अग्रायः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभति श्री ककुधामः पवित्रं मङ्गलं परम्। ईशाना प्राणदः प्राणो ज्येष्ठा ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः सरलं सर्वविश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः ब्रखाओ परिकपिर्मे आत्मा सर्वयोगविनिश्रितः। वसुर्वसुमनः सप्तः समात्मा संमितः समः अमोघा पुण्डरीकाक्षो ब्रखकर्मा ब्रखाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनि सुचिस्रवा अमृता शाश्वतः अस्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्भानुर्वीक्षसेनो जनार्दनः वेदो वेद व्यङ्गो वेदाङ्गो वेदविकविः
लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहस्रुर्जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिर्चितः अतीन्द्रः संग्रयः सर्गोद्धतात्मा नियमो यमः वेन्दो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महारबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाद्रदिक् महेश्वासो महीर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पति मरीचिर्धर्मणो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभा सुतपा पद्मनाभा प्रजापति अमृत्यो सर्वदृक् सिंहः संघाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्वत्रात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्पराक्रमः निमुखो निमिखः स्रग्वी वाचस्पतिरुदारुधिः अग्रणीर्ग्रामणी श्रीमान्याद्यो नेता अस्मरी समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात अवर्तनो निवृत्त्यात्मा सव्रतः सम्प्रमर्दनः अहा संवर्तको वहिर्नलो धरणीधर सुप्रसादा प्रसन्नात्मा विश्वद्रग विश्वभोग विभुः सत्कर्ता सत्कृतः साधुर्जनोर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः श्रेष्ठकोक्षसीचि सिद्धार्था सिद्धसंकल्पः सिद्धिदः सिद्धिसाधना ब्रखाहि ब्रखवो विष्णुर्ब्रखपर्वा ब्रखोदरः वर्धनो वर्धमानस्य विभक्तिः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः श्रीपिविष्टा प्रकाशना ओजस्तेजोद्युति धरा प्रकाशात्मा प्रतापनः रिद्धः अस्पष्टाक्षरो मंत्रश्चंद्रा सुरभास्करद्युतिः अमृतां सुद्भवो भानु सद्बिन्दः सुरेश्वरा औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव भव्यभव्यनाथा पवनः पवनो नलः कामः कामकृत्कान्ता कामः कामप्रदा प्रभो युगाधिकृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितः ईशो विशिष्टः सृष्टेष्टः शिखण्डी नवसो ब्रखः क्रोधा क्रोध कृतकर्ता विश्वबाहुर्मायधरः अच्युतः प्रदिता प्राणः प्राणदो बसवानुजः अपां निधिर्धिष्ठान् प्रवक्ता प्रतिष्ठितः अस्कन्दा स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादि देवः पुरन्दरः अशोक अस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनेभीक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्वा शरीरव्रतः महरिद्यो महरिद्धि वृद्धात्मा महोक्षो गरुणध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासना उद्भवः क्षोभणो देवः श्रीगर्वा परमेश्वरः हरणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवं परिर्धः परमष्ट स्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नयो वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः
प्राणा प्राणदा प्रणवा पृथु हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुर्ध्वजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरणस्थाणो प्रमाणं बीजं व्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णः अनिर्विण्णः स्थविष्णो भूधर्म यूपो महासखा नक्षत्रनेमिर्नक्षत्री क्षमा क्षामः समीहनः यज्ञः युज्यो महेज्यस्य क्रतुः सत्रं शतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोखः सुखदा सुहता मनोहरो जितक्रोधो वीर बाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्म कृता वत्सरो वत्सलोन्वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृत धर्मी सक्षरम् अक्षरम् अभिज्ञाता सहस्रांशुर्विभाता कृतलक्षणः गवस्तिनेमि सद्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजितपुरुषोत्तमः विनयो जयः सत्यसन्धो दशाहार्यः सत्त्वतां पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिर्नात्मा महोदधि सयोस्मितकः अजो महार्या स्वभावो जितामिन्द्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्गः क्रन्तान्तकतः महावराहो गोविन्दः सुषेणः कनकान्दगदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदाश्वाङ्गो जितिकृष्णो दृष्टः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् महाभगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिर्सप्तमः सुसंसुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्प्रकाश हरि ओं दिविस्प्रकाः सर्वद्रगव्यासो वाचस्पतिर्यो निजः त्रिसामा सामकः सामनिर्वाणं वेखजं विशको संन्यासकृक्षमा शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदः त्रिष्ठः कुमुदः कुवलेशयः गोहितो गोपितुर्गोप्ता वृक्षवाक्षो वृकप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृक्षिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छन्न संशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् चर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिहा निहा वीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशर्वपुरविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्माण्यो ब्रह्मकृत ब्रह्म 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 विवर्धन ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्माज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मः महातेजः महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः
अस्तभ्यः अस्तप्रिय स्त्रोतम स्तुति स्तोत्रारण प्रिय पूर्णः पूरयित्वा पुण्या पुण्यकीर्तिर्ननामयः मनोजवस्थिर सकलो वसुरेता वसुप्रदा वसुप्रदो वसुदेवो वसुरसुमना हविः सद्गति सत्कृतः सत्ता सद्भूति सत्परायणः सूरसेनो यदुर्श्रेष्ठः सन्निवासः सुवामुनः भूतावासो वसुदेवः सर्वासु निलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तर्मूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः सतमूर्ति सनातनः एको नैकः सवः कः किं यत् तत्पद्मनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्द्रनांगदी वीरः विषमः शून्यो घृताति शीरचलच्छलः अमानी मानदो मान्यो लोकस्वामी त्रिलोक धृक सुमेधा मेधो धन्यः सत्तमेधाधराधरः तेजो ब्रखोद्युतिधरा सर्वशस्त्रपदाम्बरा प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाष्य चतुर्वेदविदेकपातः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्गा दुराभासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तिन्तुर्वर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृताब्दमः उद्भवः सुन्दरः सुन्दो रत्नाभासुलोचनः अर्को बाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुर्क्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो नीलः अमृतासोऽमृत बपु सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित जिक्षुत्रतास्पनः नग्रोधो दुम्बरो अस्वस्थश्चारुरान्द्रनिसूदनः सहस्रार्ची सप्तजिह्वः सप्तधः सप्तवाहनः अमिर्मूर्तिर्नभो चिन्त्यो भयकृतभयान्नाशनः आणुर्बृहत्कृतः स्थूलो गण भिन्नुर्गणो महान् अधृतः सधृतः स्वायः स्वास्याः प्रागवंशो वंशवर्धनः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमाश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमिताद्दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हरः प्रियकृता प्रीतिवर्धना विहाय संगतिर्ज्योतिः सुरुचिर्हुतभोगविभोः रविर्विलोचनः सूर्यः सविता रविलोचनः अनंतो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातन तमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमोज्जितिर्शासनः सप्तादिगः सप्तशः शिशिरः सर्वरीकरः अक्रूरः पेषणो दक्षो दक्षिणाच्छमिनाम्बरः विद्युत्मवीतभयः पुण्यश्रवणकीर्तिनः उत्तारणो दुष्कृतिः पुण्यो दुःखस्वप्ननाशनः वीरः लक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापयः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशि अनादिर्भूतिर्भुवो लक्ष्मी सुवीरो रुचिरांगदः
जननो जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरा ऊर्ध्वगः सत्पथाचारा प्रणदः प्रणवः प्रणः प्राणानं प्रमाणं प्राणनिलयः प्राणव्रत प्राणजीवन तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वः अस्तरास्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञव्रत यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधना यज्ञान्तकृत यज्ञगुहिमा मन्नमन्नादि च आत्मयोनि स्वयं जातो वैखानः सां गायनः देवकी नन्दनः श्रेष्ठा क्षितिसा पापनाशनः शङ्खबृहन्नन्दनिकी चक्री सांगधन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्यः सर्वप्रहणायुधा ॐ नमः ॐ श्री नमः इति तं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितम् या इदं शृणुयान्नित्यं यस्यापि परिकीर्तयित नाशुभं प्राप्नुयात् किञ्चित् सौमुद्रेः च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्यः स्यात् शूद्रः सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजामा भक्तिमान् यः तदोत्थाय शुचिस्तत्जगत्मानसः सहस्रं वासुदेवस्य नाम्नेतत् प्रकीर्तयित यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्तमम् नाभयं क्वचिदाप्नोति वीर्यं तेजस्विन्दितै भवत्यरोगो द्युतिमानः बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्यापदा दुर्गान्यतितरित्यासु पुरुषा पुरुषोत्तमः ईश्वरनाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मृत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानामां शुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयं नैवोपजायते ॐ इमं स्तवं धियान् श्रद्धा भक्तिसमन्विता युज्येतात्म सुखशान्त श्रीधृत स्मृतिकीर्तिभिः न क्रोधो न चामाश्चर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौहो सजन्द्रार्कनक्षत्राखं दिशो भूर्भुवो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरा गन्धर्वः सैक्षोर्गराक्षसं जगद्वशी वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञैव च सर्वागमानामाचारः प्रथमं परिकल्पति आचार प्रभवो धर्मो धर्मस्य प्रभुरुच्युता ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेतं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्तं भूतात्मा भुङ्क्ते विश्वभुवग्गवेभ्यः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत या इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च
विश्वेश्वरात्मजं विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ते पुष्कराक्षं नाते यान्ति भराभवम्। ओम तत्सदिति श्रीमहाभारते सहस्रायां संहितायां वैयासिक्या मानुशासनिके पर्वणि भीष्मयुधिष्ठिर संवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं समर्पयामि। बोलिए लक्ष्मी नारायण भगवान की जय, बोलिए विष्णु भगवान की जय।